प्रधानो प्रधानः स्यात् यदि सेवा विवर्जितः। यदि सेवा विवर्जितः भवति सः प्रधानः पूर्वं प्रधानः आसीत् चेदपि पुनः अप्रधानः भवति इति तस्य एवं एवं तस्य एक आशयः। तदनन्तरं पुनः वयम् अग्रे गच्छामः। तर्हि एवमेवं मा वद इति सः उक्तवान्। तदनन्तरं किञ्चित् अहं त्यजामि इदानीं, किञ्चित् वयम् अग्रे गच्छामः। तत्र एकनिमेषः। एतं श्लोकं पश्यामः इदानीं। तत्र एतं श्लोकं पश्यामः। विद्यावतां महेच्छानां मम वीडियो गतमासीत् वा? विद्यावतां महेच्छानां शिल्पविक्रमशालिनां सेवावृत्तिविदां चैव नाश्रय पार्थिवं विना इति। विद्यावतां महेच्छानां शिल्पविक्रमशालिनां सेवावृत्तिविदां चैव नाश्रय पार्थिवं विना। तत्र वदति अरे एवं वयं जीवितुं न शक्नुमः राजाश्रयं विना। कुत्रचित् राजाश्रयम् आवश्यकमेव भवति। किमर्थम् इत्युक्ते तत्र वदति, तत्र सः वदति विद्यावतां महेच्छानाम्, अर्थात् ये विद्यावतां महेच्छानां, विद्यावताम् इत्युक्ते ये विद्यावतां विद्वान् इति, विद्यावान् विद्यावतां महेच्छानां, महेच्छानाम् इत्युक्ते विद्यावन्तः, महेच्छाः नाम महत्वाकांक्षिणः, महाकांक्षिणः, महाकांक्षिणः। पुनः के तत्र शिल्पविक्रमशालिनां, शिल्पविक्रमशालिनाम् इति। शिल्पविक्रमशालिनाम् इत्युक्ते तत्र किमस्ति? विद्यावान्, विद्यावान् इत्युक्ते ये विद्यावन्तः स्कालर्स्। अनन्तरं महेच्छानां, महेच्छाः इत्युक्ते महाकांक्षिणः, महत्वाकांक्षिणः। पुनः किं? शिल्पविक्रमशालिनः, शिल्पविक्रमशालिनः इत्युक्ते कलाकुशलाः, शिल्पादिनिर्माणे समर्थाः, ते शिल्पविक्रमशालिनः इत्युक्ते कीदृशं? कलाकुशलाः, पराक्रमिणः, विक्रमाः, विक्रमशालिनः इति पराक्रमिणः। एते सर्वे वस्तुतः किमस्ति? एतेषाम् एवमस्ति, एतेषां जीवनं नाम विद्यावतां महेच्छानां शिल्पविक्रमशालिनां सेवावृत्तिविदां चैव, सेवावृत्तिविदां चैव इत्युक्ते सेवावृत्ति अभिज्ञाः च। यदा वयं PSC टेस्ट् लिखामः न, सर्वदा MPSC UPSC इति सर्वदा लिखामः। किमर्थम् इत्युक्ते ते सेवावृत्ति अभिज्ञाः, सेवावृत्ति अभिज्ञाः इत्युक्ते सेवावृत्तिं कर्तुम् अभिज्ञाः। वयं सर्वदा टेस्ट् लिखामः, यदा क्लरिकल् टेस्ट् भवति तादृश, ते सर्वे राजाश्रयाः, ते तद्विना जीवितुं न शक्नुवन्ति। तेन कारणेन तदेव वदति सेवावृत्तिविदां चैव पार्थिवं विना न आश्रयः। सर्वदा तत्र सर्वकारं विना ते अग्रे गन्तुं न शक्नुवन्ति। पार्थिवं विना नाश्रयः। तत्र विद्यावान् भवतु, महेच्छा भवतु, शिल्पविक्रमशालिनः भवन्तु, सेवावृत्तिवित् भवतु, तेषां सर्वेषां किमस्ति? तत्र किं नास्ति? तेषां राजानं विना अन्यः आश्रयः न भवति इति। कारणम् एतौ द्वौ बुद्धिमन्तौ, कर्णकदमनकौ, कर्णकदमनकौ बुद्धिमन्तौ। तर्हि तयोः अपि इदानीं जीवनं कथम् इति तस्मिन् विषये सः प्रतिपादयति। अनन्तरम् अग्रे सः वदति, अग्रे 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 गच्छामः वयम्। अग्रिमः श्लोकः तत्र किञ्चित् अहम् अग्रे त्यजामि, किञ्चित् त्यजामि एतं श्लोकं, कारण समानार्थाः भवन्ति चेत् अहम् अधिकसमयं तत्र न यापयामि। एतं श्लोकं पश्यामः। सर्पान् व्याघ्रान् गजान् सिंहान् दृष्टोपायैर्वशीकृतान् राजेति कियती मात्रा धीमतामप्रमादिनाम् इति।
व्याघ्रान् सिंहान् धीमतामप्रमादिनाम् इति वदति। अरे कथं तर्हि राज्ञः पुरतः गत्वा कथं वयम् आत्मानं तत्र एतत् कुर्मः प्रदर्शयामः, कथं वयं तत्र गच्छामः, भयं भवति खलु इति प्रश्नः। तस्य उत्तरम् अरे नास्ति लोके, लोके तु कीदृशमस्ति, तत्र लोके तु सर्पान् व्याघ्रान् गजान् सिंहान् पश्य उपायैः वशीकृतान् पश्य, अर्थात भिन्न भिन्न उपायैः भिन्न भिन्न उपायैः वदति, भिन्न भिन्न उपाय सर्पान् व्याघ्रान् गजान् सिंहान् एतान् सर्वान् उपायैः पश्य वशीकृतान् भवन्ति। तत्र पुनः किमस्ति, विद्वान् वशी उपायैः वशीकृतान् सर्पान् व्याघ्रान् गजान् सिंहान् पश्य, एते सर्वे क्रूरजन्तवः, एते सर्वे क्रूरजन्तवः। तथापि जनाः किं कुर्वन्ति, वशीकुर्वन्ति, वशीकुर्वन्ति, भिन्न भिन्न उपायैः वशीकुर्वन्ति, वशीकुर्वन्ति इति वदति। धीमताम् अप्रमादिनां तत्र किमस्ति, राजा इति यदि मात्रा, अरे एतादृश दुष्टजन्तूनां वशीकरणं कर्तुं शक्नोति चेत् कश्चन धीमतां क्रूरजन्तवः इति प्रसिद्धाः सर्पाः व्याघ्राः गजाः सिंहाः च अपि मनुष्येण उपायैः वशीकृताः सन्ति। पश्य, एवं सति धीमताम् अप्रमादिनाम् इत्युक्ते बुद्धिमतां जागरूकाणां च नराणां राज्ञः अपि वशीकरणे न कोऽपि क्लेशः इति। राज्ञः अपि वशीकरणे न कोऽपि क्लेशः अस्ति इति। राजा भी महान विषयो नैव इति भावः। राजा को भी आराम से आप अपने वश में ला सकते इति तस्य सामान्यतः तस्य आशयः। तदनन्तरं पुनः अग्रे वदति, अग्रे पश्यतु, राजानमेव संश्रित्य विद्वान् याति परां गतिं विना मलयमन्यत्र चन्दनं न प्ररोहति इति वदति। राजानमेव संश्रित्य विद्वान् याति परां गतिं विना मलयमन्यत्र चन्दनं न प्ररोहति इति। तत्र एवमस्ति, विद्वान् राजानम् एव संश्रित्य किं भवति, परां गतिं याति। विद्वान् जनः महाराजम् आश्रित्य एव उत्तमां गतिं प्राप्नोति इति। कथम् इत्युक्ते तस्य कृते अपरम् उदाहरणं दर्शयति। किमस्ति, चन्दनं मलयं विना अन्यत्र न प्ररोहति। चन्दनं मलयं विना न अन्यत्र प्ररोहति। अर्थात् किमस्ति, चन्दनवृक्षः मलयपर्वतं विना कुत्र भवितुम् अर्हति, तत्र अन्यत्र न प्ररोहति इत्यर्थः। चन्दनस्य भवति इति वयम् अन्येषु सुभाषितेषु अपि वयं दृष्टवन्तः। मलयपुण्ड्री नारी तद् चन्दनमपि काष्ठं रूपेण तत्र उपयोगं करोति इत्यादिक सुभाषितानि वयं दृष्टवन्तः। तत्र अर्थात् मलयपर्वतेन सह चन्दनस्य तत्रैव वृद्धिः इति तस्य आशयः, तस्य उदाहरणं। तर्हि एवमेव राजानं संश्रित्यैव विद्वान् परां गतिं याति इति, तद् विना तु न भवति इत्याशयः। तेन किं प्राप्नोति, यदि भूपति प्रसन्नः सः एतं लोभयति, एषः दमनकः करटकं लोभयति, सः वदति पश्यतु किं किं प्राप्नोति तत्र, यदि भूपति प्रसन्नः भवति चेत् पश्यतु तत्र धवलान्यातपत्राणि वाचिनश्च मनोरमाः सदा मत्ताश्च मादङ्गा प्रसन्ने सति भूपतौ इति। भूपतौ प्रसन्ने सति, यदि भूपति राजा यदा प्रसन्नः भवति तर्हि किं किं प्राप्नोति, धवलान्यातपत्राणि प्रसन्ने सति, भूपतौ प्रसन्ने सति। प्रयोगं पश्यतु, अत्यन्त सरलः प्रयोगः, सति सप्तमी प्रयोगः। भूपतौ प्रसन्ने सति,
भूपतौ प्रसन्ने सति धवलानि आतपत्राणि अर्थात आतपत्राणि यदि छत्राणि आतपत्राणि धवलानि श्वेतवर्णानि महाराजः प्रसन्नः चेत् सम्मानसूचकानि श्वेत आतपत्राणि इत्युक्ते सम्मानसूचकानि भवन्ति। तर्हि धवलानि आतपत्राणि पुनः किं प्राप्नोति? सुन्दराः अश्वाः वाजिनः सुन्दराः वाजिनः प्राप्नोति। तदनन्तरं किं प्राप्नोति? सदा मत्ताश्च मातङ्गाः सर्वदा मदयुक्ताः मातङ्गाः मातङ्गाः नाम गजाः मदयुक्ताः गजाश्चापि तत्र अवश्यं प्राप्नोति। मातङ्गः इति मातङ्गलीला इति पुस्तकमस्ति। मातङ्गलीला इति गजशास्त्रं, तत्र गजशास्त्रविषये प्रतिपादयति। मातङ्गलीला इति तोलकाप्यमुनि इति अस्ति, तेन विरचितः ग्रन्थः अस्ति मातङ्गलीला। मातङ्ग इत्युक्ते हस्ति, गजः इत्यर्थः। सदा मत्ताश्च मातङ्गा प्रसन्ने सति भूपतौ इति। अर्थात् विद्वान् जनः महाराजम् आश्रित्य एव उत्तमां गतिं प्राप्नोति। चन्दनवृक्षः क्षम्यतां तदुक्तं मया पूर्वमुक्तं। महाराजः प्रसन्नः भवति चेत् सर्वमपि प्राप्यते। सम्मानसूचकानि श्वेतातपत्राणि, सुन्दराः अश्वाः, अनन्तरं पुनः मदयुक्ताः गजाः अपि सर्वं प्राप्नोति इति सर्वं वदति। एतावत् श्रुत्वा कर्णकस्य इतोपि जिज्ञासा जाता। कर्णः पृच्छति, भवान् तत्र गत्वा किं कर्तुं गच्छति? उधर जाकर क्या करने वाले हो इति पृच्छति सा। अथ भवान् किं कर्तुं मनः? भवान् किं करोति? भवान् बहु वदति अत्र एवं भवति तद् भवति एतद् भवति, परन्तु भवान् शृगालः, भवान् तत्र गत्वा किं करिष्यति? अथ भवान् किं कर्तुमनाः इति प्रश्नः। अथ भवान् किं कर्तुमनाः? कर्तुमनाः इति प्रयोगं पश्यतु। कर्तुमनाः इति एवं चेत् अधुना भवतः मनसि किं करणीयमिति अस्ति इति। किं कर्तुमनाः इति, किं कर्तुमनाः इत्युक्ते अर्थात् भवान् इदानीं किं कर्तुम् इच्छति, तत्र भवता किं करणीयं तत्र गत्वा इति। तर्हि सः वदति, कर्णकः दमनकः वदति, सः अब्रवीत्, किं वदति? अद्य अस्मत् स्वामी पिङ्गळकः भीतपरिवारश्च वर्तते। पिङ्गळकः पूर्वं चतुर्मण्डलाकारं कृत्वा उपविष्टः, वयं जानीमः। मध्ये सिंहः, तस्य निकटवर्तिनः, तस्य उपचापकाः, वार्ताहराः सर्वे बहिः। एवम् इदानीं वार्ता तद् भवन्तः जानन्ति, चतुर्मण्डल आकारं कृत्वा एव मन्त्रिणः अपि उपविशन्ति। मन्त्री भवति, तस्य इदानीं राजा नास्ति, इदानीं मन्त्री अस्ति कालपरिवर्तनेन, परन्तु स्थितिः तादृशी। चतुर्मण्डलाकारः भवति तत्रापि, पत्रकाराः वार्ताहराः सर्वे परितः भवन्ति। तर्हि अस्मत् स्वामी पिङ्गळकः किमस्ति? सद्य भीतः। अनन्तरं राजा भीतः चेत् किं भवति? राज्ञः परिवारः अपि भीतः, सर्वे भीताः, भीतपरिवारश्च वर्तते। तदेनं गत्वा भयकारणं विज्ञाय, किमर्थम् एषः भीतः इति वयं ज्ञात्वा किं कुर्मः? तत्र भयकारणं विज्ञाय सन्धि विग्रह यान आसन संश्रय द्वैधीभावानाम् एकतमेन संविधास्ये। तत्र पश्यतु, न्याय नीतिशास्त्रं तत्र प्रतिपादयति, तत्र नीतिशास्त्रस्य विवरणं करोति। वयं तत्र गत्वा तत्र किं करणीयम् इति वयं तत्र गत्वा पश्यामः। तत्र गत्वा तत्र तस्य भयकारणं ज्ञात्वा तस्य किं एतेषु षट्सु एकेन तस्य सहायं कुर्मः वयं। किं? सन्धि विग्रह यान आसन संश्रय द्वैधीभावानाम् एकतमेन इति। अत्र एकतमेन इति उपायेन कार्यं करोमि इति। तत्र वस्तुतः एते षड् तत्र किमस्ति? तत्र राजकीय पॉलिटिकल इति वदति, राजकीय राष्ट्रतन्त्रे अत्यन्त महत्वपूर्ण षड् विषयाः सन्ति एते। तत्र किमस्ति? प्रथमं तु किमस्ति? सन्धि विग्रहः यानम् आसनं संश्रय द्वैधीभावानाम् इति उक्तम्। सन्धि नाम
तत्र किमस्ति अत्र वयं पश्यामः तत्र अग्रे अग्रे अस्ति तस्य विषये प्रतिपादनम् एकनिमेषः अत्रैव अस्ति सन्धि नाम पश्यतु एतत् पश्यतु एकैकस्य विवरणमस्ति सन्धि नाम किमस्ति विरोधवतां परस्परं मेलनं सन्धि यदि राजा केनापि सह तस्य दुःखं विरोधः अस्ति तर्हि तयोः किं वदति विरोधवतां परस्परं मेलनं सन्धिः इति सन्धिः नाम सः उपायः पुनः द्वितीयं नाम किमस्ति विग्रहः अरिराज्ये दाहलुण्ठनादिकरणं विग्रहः विग्रहः नाम युद्धं शत्रुराज्येन सह युद्धं विग्रहः इति अरिराज्ये दाहलुण्ठनादिकरणं तत्र गत्वा ज्वालनम् अथवा तत्र गत्वा लुण्ठनम् इत्यादिकम् एतत् सर्वं करणं सः विग्रहः शत्रुराज्यं गत्वा स्वराज्ये नास्ति बहवः स्वराज्ये कुर्वन्ति करणीयम् अन्यराज्ये अरिराज्ये करणीयं परन्तु इदानीं स्वराज्ये एव दृश्यते सर्वदा अरिराज्ये करणीयं कार्यं स्वराज्ये कुर्वन्ति सद्यः एवं विग्रहः यदा कमपि कार्यं भवति तन्मध्येपि विग्रहः भवति अनन्तरं यानं नाम शत्रुं प्रति विचिकीर्षोः गमनं यानं शत्रुं प्रति विचिकीर्षोः यानं गमनम् इत्युक्ते आक्रमणम् आक्रमणम् तस्मात् साक्षात् गत्वा आक्रमणं तर्हि सन्धि विग्रह यानं तदनन्तरं किमस्ति तत्र आसनम् इति अस्ति चतुर्थम् आसनम् इति चतुर्थम् अर्थात् शक्तिप्रतिबन्धे सति दुर्गादिकं कृत्वा तत्र स्थितस्य कालप्रतीक्षा इत्युक्ते दुर्गाद्याश्रयणं कदाचित् सत्वरम् आक्रमणं कर्तुं वयं न शक्नुमः अस्माकं तावत् सामर्थ्यं नास्ति तर्हि किं करणीयम् अस्माकं दुर्गे एव आश्रयणं कृत्वा तत्र स्थितिः आसनं यदा अनुकूले काले पुनः युद्धकरणम् इति आसनं पुनः अपरं किमस्ति आश्रयः संश्रयः संश्रयः नाम किमस्ति बलवतः मित्रस्य आश्रयणं पश्यतु शत्रुना बाध्यमानस्य तदपेक्षया बलवतः आश्रयणं यदा शत्रोः शत्रुः मित्रम् इति यदि मम सामर्थ्यं नास्ति तावत् परन्तु अपरः कश्चन अस्ति मत्तः अपि बलवान् अस्ति अहं तस्य आश्रयणं करोमि तस्य संश्रयं कृत्वा मुख्य यः शत्रुः भवति तेन सह वयं तत्र विग्रहं कर्तुं शक्नुमः इति संश्रयः पुनः तृतीयं किमस्ति तत्र पश्यतु मित्र सन्धि विग्रह यानम् आसनं संश्रयः पुनः तत्र अस्ति अन्तिमम् अस्ति द्वैधीभावः एष द्वैधीभावः तु सर्वत्र चलति प्रबले तत्र द्वैधीभावः इति तत्र एवमस्ति अत्र किञ्चित् विवरणमस्ति तेन विवरणेन सह अहं किञ्चित् सहमतः नास्मि अत्र किमस्ति प्रबलैः सह सन्धिः दुर्बलैः सह युद्धकरणं द्वैधीभावः इति सन्देहेन अवस्थानं वा इति किमपि उक्तम् एतेन सह मम अनुमतं नास्ति एतद् व्याख्यानं मम पक्षे द्वैधीभावः नाम शत्रुसेनादिषु उपचापः विरोधोत्पादनं तत्र परस्परं कलहकारणं शत्रुराज्यं गत्वा शत्रुराज्ये स्थित्वा किं करणीयमिति द्वैधीभावः क्रियते तत्र शत्रुसेनादिषु उपचापः तदनन्तरं पुनः विरोधोत्पादनम् इति कृत्वा तेषां नाशनं तद् वस्तुतः द्वैधीभावः इत्युच्यते तर्हि एवं षड् उपायाः तत्र व्यवहारे सन्धि विग्रह यान आसन संश्रय द्वैधीभावानाम् एकतमेन संविधास्ये इति अहं तत्र गत्वा केनापि एकेन प्रकारेण राज्ञः साहाय्यं करिष्यामि तत्र एकतमेन अहं तत्र कार्यं करोमि इति तर्हि तत्र एवमस्ति तर्हि यतः उक्तं च सो अब्रवीत् ज्ञेयं किमत्र इति तर्हि तत्र एवं सः उक्त्वा कार्यं करोमि इति उक्तवान् सः करटकः आह तत्र एवमस्ति खलु तत्र सः वदति ज्ञेयं किमत्र अत्र इति यथा उक्तं च अत्र किमपि करटकः अथ कथं वेत्ति भवान् यद् भयाविष्टः अयं स्वामी एषः सः किम् इच्छति
ज्ञेयं तत् कथं भवान् अवगन्तुं शक्नोति अत्र अर्थात् सः ज्ञेयम् अत्र ज्ञेयं किम् अत्र अर्थात् तत्र किं ज्ञातव्यमस्ति इदानीं तत्र सः भयाविष्टः अस्ति वा इति तत्सर्वं भवान् कथम् अवगन्तुं शक्नुवन्ति इति प्रश्नः इत्युक्ते राज्ञः एवमेव तस्य अवस्था अस्ति इति सर्वं भवान् कथं जानाति इति तस्मिन् विषये सः पृच्छति तत्र एकं वाक्यम् अहम् अत्र न पश्यामि एतत् टेक्स्ट् मध्ये तेन कारणेन किञ्चित् मिस्सिङ्ग् लिङ्क् अस्ति अत्र पुरातन एकं पुरातन PDF अस्ति इति कृत्वा तत्र एकवाक्यम् इतोपि अस्ति तत्र अहं वदामि तद् वाक्यम् अत्र मम यत् टेक्स्ट् अहं फॉलो करोमि मम पुरतः अथ कथं वेत्ति भवान् यत् भयाविष्टः अयं स्वामी इति सः पृच्छति कर्टकः पृच्छति दमनकं पृच्छति अर्थात् भवान् कथं जानाति सः भयाविष्टः अस्ति इति भवान् कथं जानाति तर्हि एषः वदति अत्र किं ज्ञेयमस्ति तत्र अवगन्तव्यं किमस्ति तत्तु एवम् अवगन्तुं शक्यते इति सः एकं श्लोकं तत्र वदति तत्र एकं वदति उदीरितोऽर्थ पशुनापि गृह्यते हयाश्च नाकाश्च वहन्ति चोतिता अनुक्तमप्यूहति पंडितो जनः परेङ्गित ज्ञानफला हि बुद्धयः मनुस्मृतौ अपि एवम् उक्तमस्ति आकारैरिङ्गितैर्गत्या चेष्टया भाषणेन च नेत्रवक्त्रविकारैश्च लक्ष्यते अन्तर्गतं मनः इति तत्र सः वदति तत्र कथमित्युक्ते तस्य विवरणं करोति सः उदीरितः अर्थः पशुना अपि गृह्यते हयाः च नागाः च वहन्ति नोतिताः अनुक्तमपि ऊहति पंडितः जनः परेङ्गितज्ञानफला हि बुद्धयः इति तत्र पदच्छेदः तस्य तात्पर्यम् एवमस्ति वचनप्रयोगपुरस्सरम् उक्तम् अभिप्रायम् उदीरितः अर्थः पशुनापि गृह्यते पशवः अपि ग्रहीतुं प्रभवन्ति पुनः हयाश्च नागाश्च नोदिताः वहन्ति कशादिभिः कश इत्युक्ते तद् यः यानं यदा वृषभयानं चालयति तस्य हस्ते यद् भवति तत् कषः इत्युच्यते सः याने उपविश्य एवमेव मारयति तद् कषः इत्युच्यते तर्हि तत्र कषेन चोतिताः हयाः नागाश्च वहन्ति तत्र कषादिभिः नोदिताः अश्वाः नागाः इत्युक्ते गजाः इत्यर्थः सर्पाः इत्यर्थः नास्ति अत्र नागाः इत्युक्ते गजाः इत्यर्थः तर्हि चोदिताः हयाः नागाश्च वहन्ति भारं वहन्ति तद् नयन्ति आशयं ज्ञात्वा तं वहन्ति पंडितः जनः तु अनुक्तमपि आशयम् ऊहित्वा जानाति अनुक्तमपि ऊहति पंडितो जनः पंडितः जनः अनुक्तमपि ऊहति सः तस्य ऊहं करोति ऊहति तदनन्तरं पुनः उक्तं वस्तुतः परेषां भावस्य ज्ञानमेव बुद्धेः फलमस्ति परेषां परेङ्गितज्ञानफला हि बुद्धयः परेङ्गितज्ञानफला हि बुद्धयः परेङ्गितज्ञानमेव वस्तुतः बुद्धेः फलं तत्रैव बुद्धिसामर्थ्यम् इति भवान् जानातु इति दमनकः कर्टकं प्रति वदति अरे तस्मिन् राज्ञी किम् इङ्गितमस्ति इति ज्ञातव्यम् अस्माभिः तत्रैव अस्माकं बुद्धिमत्ता इति तत् कथम् अवगन्तुं शक्यते इति तद् वदति मनुस्मृतौ उक्तम् उदाहरणं वदति सः आकारैरिङ्गितैर्गत्या चेष्टया भाषणेन च नेत्रवक्त्रविकारैश्च लक्ष्यते अन्तर्गतं मनः अन्तर्गतमनः तदा अन्तर्गतमनः कथम् अवगन्तुं शक्नोति चेत् आकारैः इंगितैः चेष्टया भाषणेन च नेत्रवक्त्रविकारैः च अन्तर्गतं मनः लक्ष्यते अन्तर्गतं कथं भवति तत्र कथम् अवगन्तुं शक्नोति आकारैः इंगितैः चेष्टाभिः भाषणेन अनन्तरं नेत्रविकारेण
वक्त्रविकारेण च कस्यचित् अन्तर्गतं मनः वयम् अवगन्तुं शक्नुमः इति तत्र उच्यते। तद् येनं भयाकुलं प्राप्य स्वबुद्धिप्रभावेण निर्भयं कृत्वा वशीकृत्य च निजां साजीव्यपदवीं समासादयिष्यामि इति कन्क्लूडिङ्ग्। इदानीम् अहं किं करोमि? येनं भयाकुलं प्राप्य, पिङ्गळकः भयाकुलः, तस्य भयाकुलस्य पिङ्गळकस्य समीपं गत्वा स्वबुद्धिप्रभावेण निर्भयं कृत्वा, अर्थात् निर्भयं कृत्वा तस्य भयाकुलस्य समीपं गच्छामि। स्वबुद्धिप्रभावेण अहं किं करिष्यामि? स्वबुद्धिप्रभावेण अहं निर्भयं कृत्वा वशीकृत्य च निजां साचिव्यपदवीं समासादयिष्यामि। समासादयिष्यामि इत्युक्ते पुनरपि सम्पादयिष्यामि इत्यर्थः। पुनरपि सम्पादयिष्यामि इत्युक्तः। दमनकस्य मनोगतं स्पष्टं। राज्ञः समीपं गन्तव्यं, तत्र गत्वा तस्य सेवां कृत्वा नष्टं यत् पदं, साचिव्यपदं, सजीवपदं, तदहं प्रति सम्पादयिष्यामि इति दमनकस्य इच्छा। अद्यतन मुख्य बिन्दुः आसीत् षडुपायाः, सन्धि विग्रह इत्यादि। अद्यतन विषयस्य हाइलाइट अस्ति सन्धि विग्रह यान आसन संश्रय द्वैधी भावः इति। अनन्तरं जीवनं कस्यापि जीवनं तुच्छम् इति न चिन्तनीयं। सर्वेषामपि जन्मनः एकैकं कार्यं स्यात्, तस्य फलं स्यात्, तत् कुत्र इति अस्माभिः अन्वेष्टव्यं। तदर्थमेव नदीतीरस्य तृणस्य उदाहरणम् उक्तं। तृणजन्म इति कृत्वा निष्फलं जन्म नास्ति, तस्यापि कदाचित् प्रयोजनं भवति इति एकैकेनापि अस्माभिः चिन्तनीयं। कस्यापि जीवनं तुच्छं न, तद् नष्टं न करणीयं, तस्य सदुपयोगः करणीयः इति अद्यतनपाठः। एतावद् अद्यतन विषयः। इदानीम् अग्रिमविषयः वयम् अग्रिमे सप्ताहे मिलामः। कर्णकदमनयोः सम्भाषणम् अनन्तरं तेन अग्रे गच्छामः। कथाः इदानीम् आरभन्ते। एकैकं सुभाषितम्, एकैकं श्लोकमपि एतद् अत्यन्तं जीवनसम्बन्धी अस्ति, अग्रगमनाय प्रेरणा भवति इति कृत्वा वयं पञ्चतन्त्रम् अग्रेपि पठामः। अस्तु, धन्यवादः महोदयः। महोदयेन अद्यतन कथां महोदयः उक्तवान्। एकनिमेषः मधुकर, एकनिमेषः। तत्र आरती माने इति काचित् बालिका अस्ति। आरती, भवत्याः सन्देशम् अहं पठितवान्। आरती, भवती वीडियो ऑन करोति वा? आप वीडियो ऑन करेंगे आरती? मैं आपका संदेश पढ़ा। देखिए, मेरा उद्देश्य है संस्कृत में एक पढ़ाने का है। सो इसमें हमने अगर अलग भाषा में अगर मैं बताने को शुरू किया, ये वर्ग का जो क्या बोलते हैं, इस वर्ग का जो सोडा है, सोडा के अंदर गैस भरा हुआ रहता है। अगर सोडा थोड़कर रखा, वो सिर्फ पानी हो जाता है, वो गैस निकल जाता है। तो मेरा गैस मतलब संस्कृत में जो पढ़ाता हूं मैं, वही उसका गैस है। तो मैं इसको संस्कृत माध्यम से ही पढ़ाऊंगा। आप कोई चिंता नहीं करना। भवती किंचित् ध्यानेन शृणोतु। बी पेशेंट, पेशेंस स्थापयतु। भवती अपि अवगन्तुं शक्नोति, तत्र कापि चिन्ता नास्ति। भवत्याः सन्देशम् अहं पठितवान्। ऐ एक्नालेड्ज् युवर् मेसेज्। परन्तु अहं संस्कृतेनैव वदामि, अत्यन्तसरलसंस्कृतेन वदामि, साभिनयं वदामि। तेन प्रयत्नं करोतु। भवती पठितुं प्रयत्नं करोतु। शृणोतु, प्रथमं दिनद्वयं शृणोतु, तेन अवगमनं भवति, कापि चिन्ता न भवति। भवती तथा शृणोतु। भवती कुत्र पठति, कुत्र किं करोति, वदतु माम् एकवारम्। आरती कुत्र अस्ति, कहाँ है आप अभी, कहाँ से इसमें ज्वाइन हुआ है? पुणे प्राधिकरण। आप बोल सकते हैं, आप अनम्यूट है, आप बोलिए। पुणे प्राधिकरण। पुणे से है। ओ ग्रेट। अस्तु, भवती प्रति रविवासरम् आगच्छतु, प्रति रविवासरं शृणोतु।
भवति, चिन्ता न करणीया। अनन्तरं भवती अपि संस्कृतेन वक्तुं शक्नुयात्, राइट? आप भी संस्कृत में बोल पाएंगे, कोई प्रॉब्लम नहीं है, ठीक है? राइट, मधुकरा भवान् अग्रे गच्छतु। एषा बालिका पूर्वं लिखितवती, अहं पठितवान्, परन्तु मम पाठनसन्दर्भे अहं तद् न वदामि इति उक्तवान्। भवान् अग्रे अग्रे वदतु। इदानीं 7:00 समापनीयमिति नियमः, 5 निमेषम् अहम् अधिकं स्वीकृतवान्, क्षम्यताम्। चिन्ता मास्तु। धन्यवादः महोदयः। इदानीम् अहं प्रार्थनां गायामि। प्रार्थनया वयं अद्यतनकक्षायाः अद्यतनकक्षायाः विरामं कुर्मः। समाप्तिः न, परन्तु विरामं किञ्चित् कुर्मः। यतोहि अस्माकं एषा कक्षा निरन्तरं प्रचलिष्यति, केवलं वयम् अद्य विरमामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ओम्। वयं पुनर्मिलामः। धन्यवादः।